सर्वेभ्यः नमस्काराः। अद्य सिद्धान्तकौमुद्याः अनन्तपुल्लिङ्गप्रकरणे 12 पाठः। अक्टोबर् मासस्य 9 दिनाङ्कः। दिनाङ्कस्तु पुरातनं वर्तते अत्र, बट् आदौ अष्टाध्यायी. Anybody like to volunteer for the repetition? So I guess among people who are here, Hemaji and Krishnaji have already done it. So Mohana, would you? To unmute for me. Mohana ji. Hello. She's not here. So maybe Vasuji. Yes. Yes, please. Okay, I think we can start. Atha Maheshwarani. Sorry, I have not done the Mangalam. I'll finish that off and then we'll start. Yenakshara samam nayam adhigamya Maheshwarat kritsnam vyakaranam proktam tasmai paninaye namaha. Vakyakaram vararuchim bhashakaram patanjalim paninim sutrakaram cha pranatosmi munitrayam. Munitrayam namaskritya taduktīśvari bhavya ca वैयाकरण सिद्धांत कौमुदीयं विरच्यते. अथ माहेश्वराणि सूत्राणि. अथ माहेश्वराणि सूत्राणि. अथ माहेश्वराणि सूत्राणि. Hello. Yeah, I'm here. I cannot hear you. I thought I would be repeating after you. अथ माहेश्वराणि सूत्राणि. अयुण ऋलक ऋलृक एओङ एओङ ऐऔच ऐऔच हैवरट अयवरट लण्ण लण्ण न्यामाङणनम न्यामाङणनम झभन्य जभञ् घढधष घढधष जबगडदश खफछठथ चटतव खफछठथचटतौ कपय्य सपै शशसर हल इति माहेश्वराणि सूत्राणि. इति माहेश्वराणि सूत्राणि. इति माहेश्वराणि सूत्राणि. अथ अष्टाध्यायी.
अथ अष्टाध्यायः अथ अष्टाध्यायी प्रथमोऽध्यायः प्रथमोऽध्यायः प्रथमः पादः प्रथमः पादः वृद्धिरादैश्च वृद्धिरादैच अदेङ्गुणः अदेङ्गुणः इको गुणवृद्धि इको गुणवृद्धि न धातुलोप आर्धधातुके न धातुलोप आर्धधातुके नीति च दीधि वेवीटाम् धी वेवीताम् हलोऽनन्तरा संयोगः हलोऽनन्तराः संयोगः मुखनासिका वचनोऽनुनासिकः मुखनासिका वचनोऽनुनासिकः तुल्यास्य प्रयत्नं सवर्णम् तुल्यास्य प्रयत्नं सवर्णम् नाज्झलौ ईदूदेद् द्विवचनं प्रगृह्यम् ईदूदे द्विवचनं प्रगृह्यम् अरसोमात् अदसोमात् शे ते निपात एका जनाङ् निपात एका जनाङ् ओत् सम्बुद्धौ शाकल्यस्येतावनाश्रे सम्बुद्धौ साकल्यस्येतावनाश्रे उञ्यः ईदूतौ च सप्तम्यर्थे ईदूदौ च सप्तम्यर्थे दाधाघदाप् दाधाग्वदाप् आद्यन्तवदेकस्मिन् आद्यन्तवदेकस्मिन् तरप्तमपौघः तरप्तमपौघः बहुगणवतुडति संख्या बहुगणवतुडति संख्या श्नान्ताषट् स्नान्ताषट् डति च दति च तक्तवतु निष्ठा तवतु निष्ठा सर्वादीनि सर्वनामानि विभाषा दिक्समासे बहुव्रीहौ न बहुव्रीहौ
तृतीया समासे तृतीया समासे द्वन्द्वे च द्वन्द्वे च विभाषाजसि विभाषाजसि प्रथमचरमतयाल्पार्ध प्रथमचरमतयाल्पार्ध कतिपयनेमाश्च कतिपयनेमाश्च पूर्वपरावर दक्षिणोत्तरापराधराणि दक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् व्यवस्थायामसंज्ञायाम् स्वम् अज्ञातिधनाख्यायाम् त्वम् अज्ञातिधनाख्यायाम् अन्तरम् बहिर्योगोपसंव्यानयोः अन्तरम् बहिर्योगोपसंव्यानयोः स्वरादिनिपातमव्ययम् तद्धितश्चासर्वविभक्तिः तद्धितश्चासर्वविभक्तिः कृन्मेजन्तः कृन्मेजन्तः त्वातोऽसुङ्कसुनः त्वातोऽसुङ्कसुनः अव्ययीभावश्च अव्ययीभावश्च ओके थैंक यू थैंक यू हलन्तपुल्लिङ्गप्रकरणे पुल्लिङ्गाः अधीयन्त नकारान्तेषु बहुविधाः शब्दाः सन्ति राजन् शब्दादारभ्य सर्वेषां साधारणशब्दः राजन् शब्दः ततः कुत्र कुत्र व्यत्ययः भवति इत्येव द्रष्टव्यम् व्याकरणस्य तदेव किं pattern that is the pattern which we see in Vyakarana and everything there is a standard or a template established and everything else is defined as a deviation from that template. It is how Utsarga Apavada is nothing but that. It is the basis on which the Ashtadhyayi is built. There is an Utsarga, something which is general, which occurs in many of the cases. Tataha Apavadaha Vakshante. Vishishteshu kim kim bhavati iti. अत्र नकारान्तेषु उत्सर्गः भवति राजन् शब्दः राजन् शब्दस्य किं कार्यम् इति चेत् वस्तुतः पूर्णशब्दः ज्ञातव्यः नास्ति कार्यत्रयं विभागत्रयम् एव ज्ञातव्यं किं भवति सर्वनामस्थाने उपधादीर्घः राजा राजानौ राजानः राजानं राजानौ इत्यत्र सर्वनामस्थाने च सम्बुद्धौ इत्यनेन उपधादीर्घः भवति तदेव मुख्यं कार्यं राजा इत्यत्र न लोपः भवति इति सत्यं किन्तु उपधादीर्घः एव सर्वनामस्थानेषु प्रधानं कार्यं शसादिषु विभक्तिषु अजादौ अल्लोपः अर्थात् भसंज्ञायां सत्याम् अल्लोपो नः इत्यनेन अकारस्य लोपः क्रियते राज्ञः राज्ञा राज्ञे इत्यादि निरूपाणि भवन्ति हलादौ न लोपः प्रातिपदिकान्तस्य इत्यनेन न लोपः राजभ्यां राजभिः तावदेव ज्ञातव्यं दट् इस् आल् यू एक्चुअली हैव टू रिमेम्बर इन राजन् शब्द. You have to divide the whole set of 21 into 3. One is the Sarvanama Sthana part, the other is the Bhasamnya part, and the other is the Padasamnya part. This is the case in all Nakarantas and many of the Halantas. ततः यज्वन् ब्रह्मन् इत्येतयोः कः विशेषः राजन् शब्दात् इति पश्यामश्चेत् न संयोगादन्तात् वमन्तात्
संयोगान्तात् इति सूत्रं। संयोगान्तात् वमन्तात् इति सूत्रेण अल्लोपः निषिध्यते। वकारान्त मकारान्त संयोगः अस्ति चेत् ततः परस्य अनः लोपः न भवति। अर्थात् त्रिषु कार्येषु एकं कार्यं न भवति। यज्वनः यज्वना इति भवति। अन्यद्वयं तु समानम्। यज्वा यज्वानो यज्वानः इत्यत्र उपधादीर्घः भवति। हलादौ यज्वभ्यां यज्वभिः इत्यादिषु न लोपोऽपि भवति। वृत्रहन् शब्दः अस्ति। वृत्रहन् शब्दे किं भवति इति चेत् शौच इति सूत्रेण सुप्रत्यये परे उपधादीर्घः भवति। अन्येषु सर्वनामस्थानेषु तु इन्हन् पूषार्यम्णां शौ शावेव उपधादीर्घः नान्येषु इति निषेधात् उपधादीर्घः नास्ति। सर्वनामस्थानेषु केवलं सुप्रत्यये परे विशेषविहितत्वात् शौच इति उपधादीर्घः, अन्येषु सर्वनामस्थानेषु उपधादीर्घः नास्ति इति प्रथमम्। वृत्रः वृत्रहणौ वृत्रहणः वृत्रहणं वृत्रहणौ इति भवति। शस् प्रभृतिषु अल्लोपः भवति। वृत्रहन् अस् इति स्थिते वृत्रः न अस् अल्लोपे कृते तस्य हकारस्य होहन्तेर्निन्नेषु इत्यनेन कुत्वमपि भवति। तेन वृत्रघ न अस् वृत्रघ्नर्वृत्रघ्नः वृत्रघ्ना वृत्रघ्ने इत्यादीनि भवन्ति। हलादौ न लोपः सामान्यः। वृत्रहभ्यां वृत्रहभिः उपधादीर्घः सावेव शस् प्रभृतिषु कुत्वं भवति इति कार्यद्वयं विशिष्यते वृत्रहन् शब्दे। ततः शाङ्गिन् इशस्सिन् अर्यमन् पूषन् इति चत्वारः शब्दाः दीक्षितैः उपात्ताः। तस्मिन्नेव सूत्रे इन् हन् पूष अर्यम्णाम् इत्यस्ति। हन् इति समाप्तम्। इन्नन्तौ शाङ्गिन् इशस्विन् शब्दौ अर्यमन् पूषन्। तेषां किं भवति? शौच इति सौ उपधादीर्घः, अन्येषु सर्वनामस्थानेषु उपधादीर्घः नास्ति। शाङ्गी शाङ्गिणौ शाङ्गिणः, अर्यमा अर्यमणौ अर्यमणः इत्यादि। शसादिषु अकारः अस्ति चेत् अल्लोपः भवति। अर्यम्णः अर्यम्णा इति अकारः अन्नेव नास्ति चेत् न भवति, निमित्ताभावान् न भवति। हलादिषु न लोपस्तु भवति। शाङ्गिभ्यां यशस्विभ्याम् अर्यमभ्यां पूषभ्याम् इति। सः एक एव विशेषः। उपधादीर्घः नियम्यते सर्वनामस्थानेषु न भवति, शौ एव भवति इति। ततः शौच इति सुप्रत्यये विशेषेण विधीयते। मघवन् शब्दः। मघवन् शब्दे मघवाबहुलम् इति सूत्रेण सर्वत्र विकल्पेन तृत्वं विधीयते। तृ इति अन्तादेशः भवति नकारस्य स्थाने तकारः आदेशः भवति। अतः सर्वासु विभक्तिषु रूपद्वयं भवति। तकारान्तस्य एकं रूपं, नकारान्तस्य अपरं रूपम्। तकारान्ते अर्थात् तृत्वपक्षे किं भवति? सर्वनामस्थाने उगितचां सर्वनामस्थाने अधातोः इत्यनेन नुमागमः भवति। मघवान् मघवन्तौ मघवन्तः मघवन्तं मघवन्तौ इति तकारात् पूर्वं नकारः श्रूयते। भगवान् भगवन्तौ भगवन्तः इत्यादि। शस्प्रभृतिषु कार्यं किमपि नास्ति। मघवतः मघवता मघवद्भ्याम् इत्यादि सन्धिरेव, अन्यत् किमपि नास्ति। तृत्वाभावपक्षे किं भवति? सर्वनामस्थानेषु उपधादीर्घः। मघवा मघवानौ मघवानः मघवानं मघवानौ इति राजन् शब्दवत्। शसादिषु अजादौ विभक्तौ श्वयो मघो नाम तद्धिते इति सम्प्रसारणं भवति। मघवन् अस् इति स्थिते वकारस्य उकारे सम्प्रसारणे गुणे कृते मघोनः इति भवति। मघोना मघोनः मघोने इत्यादीनि। हलादिषु न लोपः। मघवभ्यां मघवभिः। अतः नकारान्तपक्षे भसंज्ञायां सम्प्रसारणं विशेषः। तकारान्तपक्षे सर्वनामस्थानेषु नुमागमः विशेषः। तावदेव। श्वन् युवन् इति शब्दौ राजन् शब्दवदेव भवतः पुनः भसंज्ञायां शसादिषु अजादौ विभक्तौ श्वयो मघो नाम तद्धिते इत्यनेन सम्प्रसारणं भवति उभयोः। तेन शुनः शुना श्वभ्यां श्वभिः इत्यादि भवति। एवं यूनः यूना यूने इत्यादीनि भवन्ति। सम्प्रसारणमेव विशेषः राजन् शब्दात्। अग्रे अर्वन् इति शब्दः। अश्वपर्यायः अर्वन् शब्दः। अर्वणस्तृ असावनयः इत्यनेन असौ
सुप्रत्यय भिन्नेषु प्रत्ययेषु परे तृत्वं विधीयते नकारस्य स्थाने तकारः भवति अर्वा इति सर्वनामस्थाने च धातुः इति सर्वनामस्थाने च सम्बुद्धौ इति उपधादीर्घः लोपः भवति तृत्वे कृते अन्यासु विभक्तिषु तृत्वं भवति तृत्वे कृते तकारान्तात् उगिरचां सर्वनामस्थाने अधातुः इति नुमागमः अर्वन्तौ अर्वन्तः अर्वन्तम् अर्वन्तौ इति भवति ततः किमपि कार्यं नास्ति अर्वतः अर्वता अर्वद्भ्याम् अर्वद्भिः इति केवलं सन्धिः भवति अन्यत् नास्ति पथिन् मथिन् रुभुक्षिन् इति पदत्रयम् एतेषां कृते पाणिनिनैव विशिष्टानि सूत्राणि विहितानि तान्येव स्मर्तव्यानि पथिमथिर्भुक्षाम् आत् इत्यनेन सौपरे अकारः आकारः अन्तादेशः इतोत् सर्वनामस्थाने इत्यनेन सर्वनामस्थानेषु परेषु इकारस्य स्थाने अकारः थोन्थः इति थकारस्य स्थाने न्थादेशः सर्वनामस्थानेषु परेषु कार्यद्वयम् इतोत् सर्वनामस्थाने इति इकारस्य स्थाने अकारः थकारस्य स्थाने न्थ इति भवति पन्थानौ पन्थानः पन्थानं पन्थानौ सुप्रत्यये एताभ्यां सह एतत् कार्यद्वयमपि भवति तेन सह आकारः अन्तादेशोऽपि भवति पन्थाः इति भवति ततः शसादिषु भसंज्ञायाम् अजादिषु प्रत्ययेषु भस्यटे लोपः इत्यनेन टि सम्यकस्य इन् इत्यस्य लोपः भवति पथः पथा पथे इत्यादि हलादिषु न लोपः भवत्येव पथिन्भ्याम् इत्यस्य पथिभ्यां पथिभिः ततः पञ्चन् शब्दः पञ्चन् शब्दस्य श्नान्ता षट् षकारान्ता नकारान्ता च संख्या षट् संज्ञा स्यात् इत्यनेन षट् संज्ञा भवति षट् संज्ञायां सत्यां षड्भ्यो लुक् इत्यनेन शसोः लुक् पञ्च पञ्च इति भवति नित्यं बहुवचनान्तः शब्दः जसः शसश्च लुक् भवति पञ्च पञ्च पञ्चभिः पञ्चभ्यः इत्यत्र नकारस्य लोपः फलादित्वात् परसंज्ञा अस्ति न लोपः प्रातिपदिकान्तस्य इति न लोपः आम् प्रत्यये परे षट्चतुर्भ्यश्च इत्यनेन नुडागमः भवति पञ्चन् नाम् इति नोपधायाः इति उपधादीर्घः पञ्चान् नाम् न लोपः प्रातिपदिकान्तस्य इति न लोपे पञ्चानाम् इति रूपम् पञ्चसु इत्यत्र पुनः न लोपः इदानीं नकारान्तः पुल्लिङ्गः अष्टन् शब्दः तत्र नकारान्तेषु पञ्चन् सप्तन् नवन् दशन् इति चतुर्णामपि समानानि रूपाणि there are 5 nakarantas पञ्चन् सप्तन् अष्टन् नवन् दशन् तत्र चतुर्णां समानं रूपम् अष्टन् शब्दस्य कश्चित् विशेषः अस्ति अतः अग्रे अष्टन् शब्दः स्वीक्रियते अयमपि नित्यं बहुवचनान्तः अष्ट इत्यनेन नित्यतया बहुत्वस्य गम्यमानत्वात् अयं नित्यं बहुवचनान्तः शब्दः जस् प्रत्ययः क्रियते अष्टन् अस् अस्ति अष्टन् अविभक्तौ इति अग्रिमं सूत्रम् त्रीणि पदानि सन्ति अष्टनः आ विभक्तौ रायो हलि इति सूत्रात् हलि इति अपकृष्यते इति उच्यते रायो हलि इति सूत्रम् अग्रिमं सूत्रम् प्रायेण अनुवृत्तिः कथं भवति पूर्वसूत्रात् अनुवृत्तिः इति भवति अत्र तु अग्रिमसूत्रात् किञ्चित् पदम् अपेक्ष्यते तदत्र स्वीक्रियते so the general rule of anuvritti is where a sutra from previous a word from previous sutras is taken to further sutras. That is the general thing. There are certain cases where we do an apakarsha, where we take words from the following sutras for a particular purpose. Depends on what it is. अत्रापि कथम् अपकर्षस्य निर्णयः इति चेत् व्याख्यानतः भाष्यप्रामाण्यादेव भवति अत्र रायो हलि इति अग्रिमं सूत्रमस्ति तस्मात् हलि इति अपकृष्यते
येन किं भवति अष्टनः आत्वं भवति हलि विभक्तौ हलादौ विभक्तौ परतः इति फलति अष्टनः आत्वं स्यात् हलादौ विभक्तौ अयं हलादिः विभक्तिः नास्ति वस्तुतः इदानीम् अस्माभिः किम् अधीयते अष्ट अस् इति अधीयते तत् कथमिति पश्यामः इदानीं तु अष्टनः आत्वं भवति हलादौ विभक्तौ इति उच्यते ततः अष्टाभ्य औष् इति सूत्रम् पदद्वयम् अष्टाभ्यः औष् जश्यसोषिः इति सूत्रात् जश्यसोः इति अनुवर्तते कृताकारादष्टनः परयोः जश्यसोः औष् स्यात् इति उच्यते अष्टभ्यः इति वक्तुं शक्यते तत्र अष्टाभ्यः इति दीर्घः श्रूयते तेन किं गम्यते इति चेत् कृत आकारात् यत्र आत्वं कृतं तादृशात् अष्टशब्दात् परस्य जस् प्रत्ययस्य शस् प्रत्ययस्य स्थाने औष् इति आदेशः भवति इति सूत्रस्य अर्थः अष्टभ्यः इति वक्तव्ये कृतात्वनिर्देशः जश्यसोः विषये आत्वं ज्ञापयति इदानीं प्रश्नः कृताकारादष्टनः परयोः जश्यसोः औष् इति उक्तं किन्तु कृताकारत्वं कथं सूत्र says after you have done the atva for ashtan you have to replace the just and shas with aush but in the first place how do you do the atvam because he said ashtanah atvam bhavati halado vibhaktau paratah eva atvam bhavati iti uktam katham जश्यसोः विषये आत्वं जश्यश्च सर्वदा अजादि they're always ajadi pratyaya so how do you do atva in the first place is the question तदा उच्यते इदमेव अयमेव निर्देशः ज्ञापकं भवति इति this निर्देश of Panini that Panini uses ashtabhyah when he could have used ashtabhyah itself tells that there is atva in case of jas and shas ashtabhyah iti vaktavye and Panini could have said ashtabhyah krita atva nirdeshah is using one extra matra each matra matters in Paninian Vyakarana is using a dirgha which conveys that there is a dirgha when jas and shas have had their atva done tadaiva asya sutrasya pravrittihi which means jasyasoh vishaye atvam bhavati iti anena sutrena jnayate ज्ञाप्यते if just and shas if you do not do atva in case of just and shas this sutra would never apply अष्टाभ्य औष् इत्यत्र प्रवृत्तिरेव न स्यात् कृताकारादष्टनः परयोः इति उक्तत्वात् अतः अस्य सूत्रस्य आरम्भसामर्थ्यात् अस्मिन् सूत्रे अष्टाभ्यः इति दीर्घनिर्देशात् च सूत्रकारेण ज्ञाप्यते यद्यपि हलादौ विभक्तौ एव आत्वम् इति उच्यते तथापि जश्यसोः विषये आत्वं भवति इति वैकल्पिकं चेदम् अष्टनः आत्वम् and there is one more point about ashtanah avibhaktau vaikalpikam atvam the atva is optional atrapi prashnah katham iti yatohi ashtana avibhaktau ityatra va iti va vibhasha iti va anyatarasya iti va vikalpasuchakani padani na santi tesham anuvruttirapi nasti katham vaikalpikatvam kalpyate atvasya iti prashnah अष्टनो दीर्घात् इति सूत्रे दीर्घग्रहणात् ज्ञापकात् इति उच्यते this अष्टनो दीर्घात् is a sutra which comes elsewhere we do not want it in the vibhakti prakarana actually I mean the sutra itself is not required in the vibhakti prakarana what does the sutra say it says दीर्घान्तात् अष्टन् शब्दात् परा असर्वनामस्थान विभक्तिः उदात्ता स्यात् इति सूत्रार्थः So it is something which is concerned with swaras. What we need to know is he says dirghantat ashtan shabdat para asarvanamasthana vibhakti. He says an asarvanamasthana vibhakti which follows dirghanta ashtan shabda will get some swara. Now this sutra would make sense only if there is an option of having a hrasva and dirgha.
if there is both hrasva and dirgha तदा दीर्घान्तात् अष्टन् शब्दात् परा इत्यत्र अर्थः भवति. If the dirgha is compulsory, किमर्थं दीर्घात् इति वक्तव्यम्? If the dirgha itself, if in all cases we have dirgha, why does Panini need to specify dirghat parasya parasyaha vibhaktehe udattatvam bhavati? It makes no sense. If the dirgha is compulsory, then he did not say dirghat. He can just say ashtanaha, following ashtan shabda. When he says dirghat, it means there is a hasva form and there is a dirgha form, and this svara will apply only when there is a dirgha form. अतः अष्टनो दीर्घात् इति सूत्रे दीर्घग्रहणात् ज्ञापकात् पाणिनिना दीर्घात् इति उक्तं तेनैव ज्ञायते ह्रस्वान्तः अपि अस्ति. ह्रस्वान्तत्वं कथं भवति? आत्वं वैकल्पिकम्. द आत्वा इस् ऑप्शनल. यदा आत्वं भवति तदा दीर्घं भवति, दीर्घः श्रूयते. यदा आत्वं नास्ति तदा दीर्घः न श्रूयते इति ज्ञायते. राइट? यदि आत्वं नित्यं स्यात्, if the atva were nitya, hrasvantaत् ashtan shabdaत् parasyaha vibhaktehe asambhavat, there is nowhere where the vibhakti could be following hrasvanta, and therefore dirgha grahanam vyartham syat. There is no point in Panini saying ashtano dirghat. Tenaiva jnayate न केवलं दीर्घः ह्रस्वोऽपि अस्ति. ह्रस्वः कथं भवितुमर्हति? आत्वस्य वैकल्पिकत्वात्. आत्वं विकल्पेन भवति. आत्वे कृते दीर्घः, akrute hrasvaha. So there are many things about that one sutra. I mean, that ashtana avibhakto is actually a huge, everything about ashtan shabda is a huge topic for say vakyarthas. They go on with long discussions about the whole thing. It's not just this. There are a few sutras which cater specifically to ashtan. These are two, ashtabhyaush and ashtana avibhakto. There are also some swara sutras. All of them are sort of highly they build up a lot of arguments over these sutras for different reasons. But for now, what we need to know is ashtana avibhaktau is originally stated for hali. Haladav vibhaktau attam iti uchyate. किंतु अष्टन शब्दात् जसि शसि च परे आत्वं भवति ज्ञापकात्. अष्टाभ्य औष् इत्यत्र दीर्घग्रहणात् ज्ञापकात् जश्यसोः अपि आत्वं भवति. So finally what does the sutra mean? हलादौ विभक्तौ अष्टनः आत्वं भवति, जश्यसोश्च परतः अष्टनः आत्वं भवति. That is what we have in effect. ततः तच्च आत्वं वैकल्पिकम् इत्यपि ज्ञायते. अष्टनो दीर्घात् इति सूत्रे दीर्घग्रहणात् ज्ञापकात् आत्वं विकल्पेन भवति इत्यपि अस्ति. इदानीं प्रक्रियां पश्यामः. अष्टन् अस् इत्यस्ति. अष्टन आविभक्तौ इत्यनेन आत्वं भवति. अष्ट आ अस्. नकारस्य स्थाने आकारः. आत्वं नाम अलोन्त्यस्य इत्यनेन अन्तादेशः. नकारस्य स्थाने आकारः. अष्ट आ अस्. अकस्सवर्णे दीर्घः इत्यनेन दीर्घे कृते अष्टा अस् भवति. इदानीम् अष्टाभ्य औष् इति औषादेशः. अष्टाभ्य इति दीर्घग्रहणात् कृताकारात् अष्टनः इति उक्तम्. So after you do the akara, then only you do the औष्. औष् षित्वात् सर्वादेशः. अनेकाल् षित् सर्वस्य इत्यनेन सर्वादेशः. अस् इत्यस्य स्थाने औ. अष्टा औ इति भवति. वृद्धिरेचि इति वृद्धौ अष्टौ इति रूपम्. पुनः अष्टौ. शस् प्रत्यये परेपि अष्टौ. जसि शसि च समानं. देयर इज नो डिफरेंस. उभयत्र अष्टना विभक्तौ इति आत्तं भवति. अष्टाभ्य औष् इति औत्तमपि भवति. परमाष्टौ इत्यस्ति. परमाश्चतौ अष्टौ च इति विग्रहे अष्टन शब्दस्य प्राधान्यमस्ति. सो ही इज शोइंग what happens when it is pradhana. Pradhanye atvam औषादेशश्च भवति. So whenever ashtan shabda has pradhanya,
तत्पुरुषसमासे कर्मधारये विशेषतः यदा उत्तरपदप्राधान्यमस्ति उत्तरपदार्थस्य प्राधान्यं तदापि आत्वम् औषादेशः भवति. So there also we have atva औषादेश. It's set. Gauna, what happens in Gauna we will see later. Gaunatve kim bhavati iti agre uchyate. Idanim tu bhavati. Ashtabhihi. Ashtan bhis ityasti. Ashtana bhakto vityanena atvam krute ashta abhihi. Savarnadirghe ashtabhihi. Ashtabhyah. Dirghah shruyate. Ashtan am इत्यस्ति आम प्रत्ययः षट् चतुर्भ्यश्च नकारान्तत्वात् श्नान्ता षट् इत्यनेन षट् संज्ञा अस्ति षट् संज्ञायां सत्यां षट् चतुर्भ्यश्च इत्यनेन नुडागमः भवति अष्टन् न आम् इदानीं हलादित्वम् अस्ति न आम् नुडि कृते हलादित्वं भवति हलादौ विभक्तौ अष्टन आविभक्तौ इत्यनेन आत्वं भवति आत्वे कृते अष्ट आ नाम इति भवति सवर्णदीर्घे कृते अष्टानाम् अष्टासु अत्रापि दीर्घः भवेत् this was because of my typing error अष्टासु इति भवति अष्टन् सु इति स्थिते हलादित्वात् नकारस्य स्थाने आकारः अष्टासु इति भवति एतत् सर्वम् आत्वपक्षे आत्वाभावे आत्वं वैकल्पिकम् इति उक्तम् आत्वाभावे अष्ट अष्ट इत्यादि पञ्चवत् यथा पञ्चन् शब्दस्य रूपाणि तथा अष्टन् शब्दस्यापि भवन्ति so ashtan has one form like panchan and the other form is where you have the atva and you hear the dirgha ashtau ashtau ashtabhihi ashtabhyah ashtabhyah ashtanam ashtasu नगानन्तः पुल्लिङ्गः अष्टन् शब्दः ज्ञापकात् सिन्स् अष्टाभ्यः इत्यत्र दीर्घनिर्देशात् ज्ञापकात् अष्टनाविभक्तो वित्यनेन जश्शसोः औत्वं भवति औत्वे कृते जश्शसोः औष् अष्टाभ्यौष् इति औषादेशे कृते अष्टौ इति रूपम् आत्वाभावपक्षे श्नान्ता षट् इति षट् संज्ञायां षड्भ्यो लुक् इत्यनेन जश्शसोः लुक् भवति लुकि कृते नकारस्य नलोपः प्रातिपदिकान्तस्य इति नलोपः अष्ट अष्टौ इत्यपि साधु अष्ट इत्यपि साधु both of them are correct but वैयाकरणास् tend to use अष्टौ सूत्र प्रवृत्तिं प्रदर्शयितुम् अष्टौ इत्येव उपयुज्यते but अष्ट is also correct there is nothing wrong in using अष्ट हलादौ विभक्तौ वैकल्पिकम् आत्वम् अष्टाभिः अष्टभिः अष्टाभ्यः अष्टभ्यः अष्टासु अष्टसु इति सर्वत्र आत्वं विकल्पेन भवति आत्वे अकृते नलोपः प्रातिपदिकान्तस्य इति नलोपे अष्टभिः अष्टभ्यः अष्टसु इति रूपम् आमि किं भवति नुट् नुडागमः क्रियते नुडागमे आत्वे कृते अष्टानाम् इति भवति अष्टन् आम् अष्टन् नाम् अष्ट आ नाम् अष्टानाम् इति आत्वाभावे तु नुडागमस्तु भवति षट्चतुर्भ्यश्च इत्यनेन नुडागमः नोपधायाः इति उपधादीर्घः नलोपः प्रातिपदिकान्तस्य इति नलोपः रूपं तु समानम् in both cases whether you have atva or do not have the atva रूपा will be the same in case of षष्ठी बहुवचने रूपं समानं भवति अष्टानाम् इति भवति okay any questions about ashtan Soumya ji, can you hear me? yes yes tell me yes my question is why bring in the apakash and rayu from rayu kali if ashtana vibhakta applies to all vibhakti forms and then if you had put the va or anyatarasyam or something like that it could have given the option ashtana vibhakta va kind of thing. It would have been simpler, right? Why bring in the... Exactly. Yeah. Good question, and I'm glad somebody brought it up without me having to actually tell the question and then give the answer.
The question is asking is ashtana avibhakta ityatra apakarshah kritah. Hali iti apakarsham kritva haladau vibhaktau eva atvam bhavati iti sadhitam. Apakarsha is not a usual technique. It is an out of way. We need it. We use it only when we really need it. We did all that, and then finally we ended up saying in Ashtan, since it is Nitya Bahuvachananta, there are two ajadis, or rather three ajadi vibhaktis, Jashas and Am. The rest are haladis. Am pratyaya nut bhavati, so that is also converted to haladi. So we have only two ajadi vibhaktis, which is Jash and Shas. So what would be the use of doing the hali apakarsha would be to prevent atva for Jas and Shas. But finally, using samyapaka, we ended up saying tatrape atvam bhavati. Means sarvasu vibhaktishu atvam kritam. Kimartham hali iti apakarsha kritah. What was the reason for bringing in hali from rayo hali and saying halado vibhakto eva atvam tataha jnapakena jashasoho atvam. Why? Tada sahadarshi गौणत्वे तु अन्त्वाभावे राजवत्. अष्टन् शब्दस्य गौणत्वे किं भवति? यदा समासः समासे अष्टन् शब्दस्य प्राधान्यं नास्ति तदा का स्थितिः इति पश्यामश्चेत् प्रियाः अष्टौ यस्य सः इति समासे बहुव्रीहि समासे प्रियाष्टन् शब्दः प्रियाष्टा प्रियाष्टानौ प्रियाष्टानः atva bhave rajavad. So when there is no atva is vaikalpika. Yada atvam na bhavati tada rajavat. Raja rajano rajanah itivat. Priyashta priyashtano priyashtanah priyashtanam priyashtanau iti bhavati. Adau uttaram vadami tasya prashnasya. Priyashtan shabde yada gaunatvam asti tada haladau vibhaktaveva atvam apekshate. Tadartham tatra hali iti apakarshah kritah. वस्तुतः हलादौ विभक्तौ एव आत्मं यदा गौणत्वं भवति तदा अजादौ विभक्तौ आत्मं नेष्यते. When Ashtan Shabda happens to be gauna, then we do atva only when it is haladi vibhakti and not in case of ajadis. That is why the hali apakarsha was needed. Once the apakarsha was done, what to do for the plain Ashtan Shabda, where even for Jas and Shas we need it, and that is why we used Jnapaka. Bhashyakara had to see both. First thing, when Ashtan Shabda is gauna, tada haladaveva ishyate. Kintu yada pradhanyam asti, tada jashasorapi ishyate. Katham sadhaniyam iti chete. Hali iti apakarshena halado vibhaktaveva atvam iti samanyataya uktam. Tataha jasashoha vishaye katham atvam iti prashne ashtabhya aush iti jnapakat atvam bhavati iti sadhitam iti uttaram. इदानीम् अष्टन् शब्दस्य गौणत्वे तर्हि कथं रूपाणि भवन्ति इति चेत् उच्यते आत्माभावे आत्मं नास्ति इति चिन्तयामः. राजन् शब्दवत् प्रियाष्टन् शब्दः आदौ सर्वनामस्थानेषु उपधादीर्घः भवति. शसि प्रियाष्टनः इति उच्यते. प्रियाष्टन् अस् इत्यस्ति. अल्लोपो नः इत्यनेन अल्लोपे प्रियाष्टनः इत्यस्ति. प्रियाष्टनः प्रियाष्टना इत्यादि रूपम. प्रियाष्टभ्याम प्रियाष्टभिः इत्यत्र लोपः प्रातिपदिकान्तस्य इति नलोपः. पूर्णं राजवत्. देयर इज नो डिफरेंस इज व्हाट वी अराइव एट फाइनली. किन्तु मध्ये प्रश्नः अस्ति प्रियाष्टनः इति रूपं कथम् इति प्रश्नः. हाउ आर वी डूइंग प्रियाष्टनः? किमर्थं प्रश्नः इति चेत् विल सी हियर. प्रियाष्टन् अस् इत्यस्ति. अल्लोपो नः इत्यनेन अल्लोपः क्रियते. प्रियाष्ट न अस्. इदानीं ष्टुनाष्टुः इत्यनेन नकारस्य ष्टुत्वं प्राप्नोति. राज्ञः इत्यत्र किं कृतं? राजन् अस् राज न अस् इति कृते स्तोष्टुनाष्टुः इत्यनेन नकारस्य ष्टुत्वे राज्ञः इति जातम्. तथैव अत्रापि टकारात् परस्य नकारस्य ष्टुनाष्टुः इत्यनेन ष्टुत्वे नकारः श्रूयेत. प्रियाष्टनः इति नकारः नास्ति, रूपे नास्ति. कथं ष्टुत्वस्य वारणम् इति प्रश्नः. How do we prevent shtutva here? Okay. So this question takes some time to answer. So I'll skip this part. We'll just skip this part of how Shatva Nivarana is done here and move on to the actual forms. Okay.
finally we end up saying there is no shtutva. Shtutvam na bhavati iti siddhantah. Priyashnu as rutve visarge krute priyashnah iti rupam. Katham shtuttasya varanam iti drashtavyam. Shvah pashyamah. Priyashtana ityadi. If you look at the final thing, you have priyashtanam, priyashtanau, priyashtnah, priyashtna, priyashtabhyam, priyashtabhihi. Haladishu vibhaktishu nalopah pratipadikāntasya ityanena nalopah bhavati. So when there is no atva, priyashtan is completely like rajan, except that, I mean, in case in the place of shtutva there should have been shtutva, there is no shtutva. Tadvihaya anyat kimakopi visheshah nasti. Jasyasoho anumiyammanam atvam pradhanye eva. Now we come back to what happens here. We said jasyasoho atvam bhavati, pradhanye eva bhavati. Anumiyammanam atvam. Anumana is where you, atva is not directly told in jasyanshas, right? It has been haladav vibhaktaveva atvam vihitam. Jnapakat jasyasoho atvam bhavati iti anumiyate. Tattu pradhanye eva bhavati. The atva for jas and shas will happen only when ashtan shabda is pradhana, natu gaunatayam. Yada ashtan shabdasya gaunatvam asti tada na bhavati. Tena priyashtnah haladaveva vaikalpikam atvam. Therefore, for priyashtan, the atva will only be in case of haladi vibhaktis. Which are the haladi vibhaktis? Adau supratyah asti. Priyashtan su ityasti. Nakarasya sthane akarah. Priyashta su भवति. ऋत्वं विसर्गः प्रियाष्टाः इति सुप्रत्यये प्रथमविभक्तौ एकवचने रूपम्. अनन्तरं प्रियाष्टाभ्यां प्रियाष्टाभिः इत्यादि हलादौ प्रियाष्टासु प्रियाष्टाभ्यः प्रियाष्टासु इति सर्वत्र आत्वं भवति. प्रियाष्टनो राजवत् सर्वं हाहावच्चा परं हलि इति वाक्यमस्ति. प्रियाष्टनः प्रियाष्टन शब्दस्य राजवत् सर्वं सर्वाणि रूपाणि राजवत् भवन्ति. एकं रूपं राजवत् भवत्येव. अपरं हलि हलादौ विभक्तौ अपरमपि रूपं भवति हाहावत्. आकारान्तः पुल्लिङ्गः हाहा शब्दः धीतः. आकारान्त पुल्लिङ्ग. So since there is atva, हलादौ विभक्तौ आत्वं भवति इत्यतः आकारान्तस्य एकं रूपं भवति. तत्तु हाहावत् भवति. Yes, Vichandanji, you have questions? Yeah, while discussing Priyashtaha, you said Hali, but isn't it Sarvanamasthana? The Prathama first. It just says Hali Vibhaktau. The sutra says Ashtanaha Vibhaktau and Hali. It does not require Pada, I mean, even if it required Pada Samaya. No. I mean, there is no Sarvanamasthana or Sarvanamasthana distinction there. अष्टना विभक्तौ इत्यत्र केवलं विभक्तौ इति उच्यते. हलि इति अपकर्षणात् हलादौ विभक्तौ. Any vibhakti which is haladi. So other than the bam sangya, other than bha sangya, anything which hali. Okay. So whenever we are discussing bha and pada, we see asarvanamasthane would apply. Okay. Because it says vadishu asarvanamasthane and yachibham. Right. But in this discussion does not have that part included. Then why do you say hali? If I said all vibhaktau, then we could have included all, right? We are still selling hali, which means we only... we don't need it in ajadi vibhaktis. Au, as or a. We're just trying to. We want it only in vibhaktis. We start with hal. Okay. Whether it is sarvanamasthana or not sarvanamasthana, that distinction is not required. Okay, thanks. Yeah. So priyashtan shabdah. Atva bhave rajavad rupani bhavanti. So when there is no atva, everything in blue is where you don't have the atva. Rajan shabdavat. Sarvanamasthane upadha dirghah. Shasadishu ajadau allopah. Haladau nalopah. Rajavad rupani. Haladau vibhaktau vaikalpikam atvam. So you have priyashtaha, priyashtabhyam, priyashtabhihi, priyashtasu, etc.
So this is the reason why we have hali iti apakarshah. Gaunatve haladau vibhaktavev atvam apekshite. Okay. So these are the forms. There is one technical discussion about why and what, which we will see tomorrow. Okay. येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्. मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते. The organizer has ended the session, and this call